மகாபெரிவா சரணம். நான் ராஜேஷ் வைத்யா பேசுகிறேன். மகாபெரிவா சுப்பிரபாதம் பற்றி சொல்லணும்னா, ஒரு தடவை காஞ்சி மடத்துக்கு நான் பெரிவாளை பார்க்குறதுக்காக போயிருக்கும்போது அதிஷ்டானத்தில் பெரிவாளுடைய தரிசனத்தை முடிச்சுட்டு புது பெரிவாளை நமஸ்காரம் பண்ண போயிருந்தேன். புது பெரிவா தரிசனம் முடிச்சும் போது புது பெரிவா சொன்னால் ஒரு புக்கு என்கிட்ட கொடுத்து, இதில் மகாபெரிவாளுடைய சுப்பிரபாதம் இருக்குது, அதை வந்து சுப்பிரபாதம் டியூன்லேயே நீ பண்ணி கொடு எனக்கு, நான் டெய்லி கார்த்தால எங்கள் மடத்தில் போடுறேன் அப்படின்னா உத்தரவு பெரிவான்னு சொல்லிவிட்டு அதை வாங்கிட்டு பெரிவாளை நமஸ்காரம் பண்ணிவிட்டு பாலப்பெரிவாளை பார்க்க போயிருந்தேன். பாலப்பெரிவாளை பார்க்கும்போது இந்த மாதிரி சொன்னேன், இந்த மாதிரி புது பெரிவா எனக்கு இது பண்ண சொல்லியிருக்கா சுப்பிரபாதம் உத்தரவு அப்படின்னு. உடனே பாலப்பெரிவா இன்னொரு ஸ்லோகம் பஞ்சகம்னு ஒரு ஸ்லோகம் ஒன்று கொடுத்து அதோட இதையும் சேர்த்து பண்ணிவிடும் அப்படின்னு சொன்னான். பெரிய பாக்கியம்னு சொல்லிட்டு வந்துட்டு டாக்டர் நாராயணன் அப்படின்னு அவர் தான் பாடியிருக்கார். ஸோ அவரோட சேர்ந்து இதை ஒரு நல்ல நாளில் பண்ணணும் அப்படின்னு சொல்லிட்டு கரெக்டாக ஒரு குருவாரம் அன்றைக்கி அனுஷம் அமைஞ்சது கரெக்டாக. ஸோ அன்றைக்கி வந்து வெடிகாத்தால் அந்த பிரம்ம முகூர்த்தத்தில் நானும் அவரும் குளிச்சுட்டு மடியாக என்னுடைய ரெக்கார்டிங் ஸ்டுடியோவில் மகாபெரிவா சுப்பிரபாதமும் இந்த பஞ்சகமும் ரெக்கார்ட் பண்ணியிருக்கோம். அது ரொம்ப பிரமாதமாக பெரியவா அனுகிரகத்தில் வந்திருக்கு. அது எல்லோரும் கேட்டு ரசிங்கோ. பெரியவா அனுகிரகம் எல்லாருக்கும் கிடைக்கட்டும். Thank you so much. Mahaperiyava சரணம். श्रीकाच्यां भगवत्पादैरादिमैरवतारिते मूलाभ्राय महापीठे षाष्टषष्टितमो गुरुः। भूद्वानर्गप्रभावैः स्वैस्त्रैलोक्यं मङ्गलं कुरु कामाक्षिरूपसम्पन्न दिव्यमङ्गल विग्रह। द्वितीय भगवत्पाद नाम वैभव विश्रुत महास्वामीति विख्यात कीर्तनीय गुणोज्ज्वल। अव्याज करुणा पूर्ण दीर्घाक्ष स्वर्णभास्वर जीवन मुक्ताघ्रणीं नित्यं जगतां मङ्गलं कुरु। यस्माद्वबोध्युमिह लौकिकजीवतत्त्वं सर्वोऽपि जाग्रति हि लोककथा स्वकस्मात्। दिव्यं स शङ्करवदेव सुलौकिकः सन् श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। दुर्गास्तवो रचित एव पदार्थपुष्टः पित्रार्पितं लसति रिक्थमिवात्र भक्ते। मातेव यत्प्रतिपदं जुष्माणारात् श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। यः शोकमोहरहितः स हि गण्यतेऽत्र ज्ञानीति नेषदपि शिष्यवराय विद्भिट्। शिष्य ब्रह्म निगमयन् निगमान्तमूलम् श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। नीरे वसन्न नुनयैरपि मीनजीवः किं वसमीप्सति कदापि वरिष्ठदुग्धे। एवं स्वशक्तिमनुपालयतेति सूक्त्या श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। ऋग्वेदि विप्रकुलमादरसम्भृतं ते सम्पूर्णकुम्भमुपदि कुरुतेऽनुसन्ध्यम्। वेदार्थवाचनकृते निधियोजनान्ते श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। भक्त्या स्वमातृपितृगुर्वनुबद्धसेवा। सर्वस्य शोभत इति श्रुतिसारवाचम्। मातेव वत्सलतया ह्युपदेष्टुमस्मान् श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। धूतो यदीयमहसा नुतमोऽनुशङ्कः प्रज्ञानवारिज विकासनमप्यकारी तं मन्दहासमिह भासय भक्तवर्गे श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। भीतं न भीषयति भागवतं शरण्यो रक्ष्यत्यपीति करुणावरुणालयः सन् स्वस्यैव तैर्विर्षदयं कृतकैरुदारैः श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। पावै षडङ्ग सदसामभिसंहितानाम् ऐक्यं फलं बहुविधं विदधानाद्यः आचार्यपाद इव सद्गुरुपादनाम्ना श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। आब्रह्मकीटजननी यदि सैव गीता वर्णाश्रमान्तरविधायकवाहिनीति शिष्योग्धताशय विरोधमिति व्यपोह्य श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। शास्त्रं चतुर्विधमितिह विमर्शधृष्ट्या व्यासीयसूत्रगणनेन विबोधयन्नः शास्त्रार्थवित्तं हृदामभिमानजैत्रम् श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। षष्ठी समासविधयेति जगद्गुरूक्तिं व्याख्याय विस्मयवशादपि सन्दिहानम् काशीस्थपण्डितगणं परथा विजेतः श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। धर्मस्थितिर्भवति ह्याचरणेन नित्यं साहाय्यकं तु कुरुते भुवि तत्प्रचारः इत्यादि षण्णधिकताजितरामधर्मः श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। आङ्गूलेतिहासघटितेषु स गीतनाट्ये षड्दर्शनेषु च कुशाग्रधियाधिवक्ता सारस्वतं पदमलङ्कुरुषे गरीयन् श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। यद्यदीयमनिशं कुरुते मनस्तत् रूपं च भावमभियान् भगवानिवाध्य शिष्याननिहृषदिशा परिपालयन्नः श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। संयुक्ता राष्ट्रसमितावभिरूपसंज्ञान् उद्दिश्य गापितसुगीतमुखोपदेशः भूयात् स सज्जनहिताय च दीनबन्धो श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। वेदस्य शास्त्रनिवहस्य च देवधाम्नां कन्यागवां स्थविरपूजकदीननन्दृणां सौहित्यहेतुनिधियोजनमुज्ज्वलं ते श्रीचन्द्रशेखर गुरो कुरु सुप्रभातम्। उद्यापितादिमनटालयतः सतारा ताराग्रहार जनता महिता बभूव अध्यापि सन्निधिवशात्तदनुग्रहार्थ श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। बृन्दास्तथावककृपाभरधारया सा ध्यौरेव नूनमधरि क्रियते सतारा। काञ्च्यां हि सन्ति विबुधा गुरुवारसभ्याः श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। धर्मयं च सामयिकमेव यदीश्वरस्तत् कर्तुं न कर्तुं पूर्वतयापि कर्तुं विस्माययन्न रिबलसाधुजनान् स्ववृत्तैः श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। पादक्रमो लसति भारतपुण्यभूमौ आवर्तितस्तव हि पावितपां सुधामा। भूयोऽपि काङ्क्षित फलान्युपनेतुमस्मान् श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। काञ्चीपुरे गुरुवरैर्भृतपीठभक्ताः दीनान दीनमत्यशिथिलानमग्नाः भीतान भीतिविवशा न रुदन्त्यनाथाः श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। साम्राज्यमास्तिकतृषा ध्वनिदं युगीनं बाभादि सर्वमपि दीर्घमठाधिपत्ये इत्येव गीतयशस्तव सुप्रभातम् श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। सत्यव्रतस्त्वमसि तत्सूलभोपसेव्यम् मार्गं प्रदर्श्य महनीयदशोपदेशैः अस्मादृशानपि समुत्सुकयन्महात्मन् श्रीचन्द्रशेखरगुरो कुरु सुप्रभातम्। श्रीमज्जयेन्द्र विजयेन्द्र विनेयमुख्यैः आराधितः सदसि काञ्चन बिल्वपत्रैः उद्दीपयन्।